సారస్వతం విష్కిందమానం
मैत्रगुंशदः धातुर्द्वासितम् बृहस्पतेरुन्नीतम् सवितुः प्रक्रान्तम् द्यावापृथिव्यद्वत्क्रियमाणम् अनीन्द्राग्नमुपसन्नम् अग्नेः पूर्वाहुतिः प्रजापतेरुत्तरा ऐन्द्रगुं हुतम् दक्षिणत उपसृजति पितृलोकमेव तेन प्रीणाति पितृलोकमेव तेन जगति प्राचीमावत्र गति देवलोकमेव तेन जगति उदीचीमावृत्यदोग्धि मनुष्यलोकमेव तेन जगति पूर्वौ दुह्या ज्येष्ठस्य ज्येष्ठिनेयस्य यो वा गतश्री स्यात् अपरो दुह्यात् कनिष्ठस्य कालिशिनेयस्य यो वा बुभूषेत् न संवृशति पापवस्य तस्य व्यावृत्यै वायव्यम् वा एतदुपसृष्टम् आश्विनम् दुह्यमानम् मैत्रम् दुग्धम् अन्यम् न उद्वास्यमानम् वाष्ट्रमुन्नीयमानम् बृहस्पतेरुन्नीतम् सवितुः प्रक्रान्तम् द्यावापृथिव्यग्रह्रियमाणम् ऐन्द्राग्नमुपसादितम् सर्वा आभ्यो वा एष देवता आभ्यो जुहोति यो अग्निहोत्रम् जुहोति यथा खलु वै धेनुम् तीर्थे तर्पयति एवमग्निहोत्री यजमानम् तर्पयति श्रुत्यति प्रजया पशुभिः पशुवर्गम् लोकम् जानाति पश्यति पुत्रम् पश्यति पौत्रम् प्रजया पशुभिर्मिथुनैर्जायते यस्यैवम् विदुषो अग्निहोत्रम् जुह्वति यजुचैनदेवम् वेदात् त्रयमेधासन् त्रिरेको अग्निहोत्रमजुहोत् सकृतेकः तेषाजुहोत् सरजाजुहोत् यो द्विषा सकृत कतूष्णी यजुषायुहोर्यश्च तूष्णी ्यादृशाचित्पूर्वाहव्याुष्णीमुत्तरा एवद्धि अवर्धे अन्यज्योतिर्ज्योतिरग्निस्वाहे ज्योति रेत एव दधाति सूर्यो ज्योतिर्ज्योति स्वाहेति प्रातः एव हितम् व्रजमयति एतो वा एतस्य हितम् न प्रजायते यज्ञाग्निहोत्रमहुतम् सूर्योऽभ्युदेति यद्यन्ते स्या
अग्नेन सुपथारागे अस्मान् विश्वान् देव भगनान् विद्वान् योज्यत् मज्जुहगाणमेनो भूतिष्ठान् ते नमः भक्तिं विधेम सोमो वा एतस्य राज्यमादत्ते यो राजा सन्राज्यो वासो मे न यजते देवकुमारेतानि हवीपुंसि भवन्ति एतावन्तो वै देवानागुं सभाः त एवास्मै सभान् प्रगच्छन्ति त एनं पुनः सुमन्ते राज्याय देवसु राजा भवति यो वेदानौ स्वर प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अप्नौ यो अप्सु य ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु समुष्टु हि यस्विषुः सुधन्वायो विश्वस्य क्षयाति भेषजस्य यक्ष्वाहेन्दुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिमर्शनः ये सहस्रमयुतं पाशा मृत्यो मर्त्याय हन्तवे या सर्वा नव यजामहे मृत्यभे स्वाहा प्राणानां ग्रन्थेनाभ्यायस्व नमो रुद्रपतन् देवी हुं शरणमहं प्रपद्ये सुतरसि तरसे नमः पद्मे त्वं पारयानभ्यो अस्मान् स्वस्ति जिरति दुर्गाणि विश्वा ीम उरान उर्मे भवातोकायतनयाय संयो आख्यायनाय विद्महे कन्यकुमारि धीमहि तन्नो दुर्गाय विद्महे अमृतपाशहस्ताय धीमहि तन्नो धन्वन्तरीं प्रचोदयात् स्वाहां यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्तिरमाङ्गुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथोर्यं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति पूर्णाहुतिमुहूर्तस्तु मुहूर्तोऽस्तु ॐ वज्रनखाय विद्महे तीक्ष्णरक्तिष्ठाय धीमहि तन्नो नारदिगुणः प्रचोदयात् सर्वस्याप्यै सर्वस्य विद्वै सर्वमेव तेन आप्नोति सर्वं जयति सन्ततश्रीरस्तो नमस्तदन्मङ्गलानि भवन्तो नित्यश्रीरस्तो नित्यमङ्गलानि भवन्तो अवधूतचिन्तना